शिवसुताय श्रीवरवरदमूर्तये नमो नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम्। अश्वपूर्वां मृगमध्यामर्दिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी विशतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिमुपक्वये श्रियं चन्द्रां प्रभासां यशसा जलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये। लक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽतबिल्वः तस्य फलानि तपसा निधं त्वमायान्तरायाक्षभाक्षा लक्ष्मीः उपयेतु मां देव सकट्येत्यष्टमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्णद मे गृहात् गन्धद्वारान्दुरादर्शान्त्यपुष्टान्तरेषिणीः ईश्वरीं सर्वभूतानां कामिमपक्वये श्रियं मनसः काममाकोतिं वाचः सत्यमशीतिः पशूनां रूपमन्यस्य महि श्रेष्ठतामिषः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवसमे गृहे नितदेवीं मातरं श्रियं वासये मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यज्ञरणीं मृष्टिं सुवर्णां निर्माल्यं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं प्रभूतं गायोदाश्वस्वाहान्देयं पुरुषानहं यश्चिप्रयतो भूत्वा दुर्गाराज्यमन्महम् श्रियपञ्चदशं च श्रीकामसरतं जपेत। ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुतं स्मरामि। ॐ गरुडगम्बजगस्थापनमुहूर्तः सुमुहूर्तो नित्यन गृह्णन्तु सुमुहूर्तो अस्तु। ॐ अवाहितवता स्फुरिता प्रसन्ना निरधा भवतु भवतु तदेव लग्नं सुगं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुतं स्मर। भूमेला ओय ओय ತಳಿಯ ಓಪನ್ ಆಗು ತಳಿಯ ಭೂಮಳೆ ಓಪನ್ ಆಗುತ್ತೆ.